विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। सच्चिदानंद रूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः श्रीकृष्णाय वयं नुमः। मेधासी देवी विदिताखिल शास्त्र सारा दुर्गासी दुर्ग भवसागर नौर संगा श्री कैटवारी हृदयेक कृताधिवासा गौरी त्वमेव शशिमौलिकृत प्रतिष्ठा या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियामृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नता स्वपरिपालय देवि विश्वम् तां त्वां नता स्वपरिपालय देवि विश्वम् तां त्वां नता स्वपरिपालय देवि विश्वम्। અહીંયાથી વિઘ્નહર્તા ગણેશ ભગવાન પૂર્ણ પુરુષોત્તમ શ્રી કૃષ્ણ પરમાત્મા, ત્યારબાદ કુળદેવી અને માતૃકાની વંદના થઈ। આવો સર્વે ગ્રહોને પણ એક વંદના કરી દઈએ। અહીંયાથી આદરણીય પરમ પૂજ્ય અમારા ભૂદેવ જયેશ દાદા જ્યારે આ બધા દેવોની વંદના કરી રહ્યા છે ત્યારે અમે પણ અહીંયાથી સંગીત સાથે શ્લોકોનું ગાન કરીએ। ઓમ ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरुश्च शुक्रः शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। मुरारे त्रिपुरान्तकारे भानुः शशि भूमि सुतो बुधश्च गुरुश्च शुक्रः शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु सर्वे ग्रहा शान्तिकरा भवन्तु। श्री नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च
दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणनायकाय गणदैवताय गणाध्यक्षाय धीमहि गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि गणनायकाय गणदैवताय गणाध्यक्षाय धीमहि गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि सा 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 रे रे सा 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 नी नी सा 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 प नी सा रे सा नी नी सा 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 रे रे सा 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 नी नी सा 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 प म रे सा नी नी सा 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 रे रे सा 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 ध रे म प प प रे सा नी नी सा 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 रे रे सा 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 नी नी सा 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 प नी सा रे सा श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरम् श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरम् अर्पयामि नमस्तुभ्यं कमलापतिरूपदृक् कमलापतिरूपदृक्
कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कंकणं सर्वांगे हरिचन्दनं सुललितं कंठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते कुर्यात् सदा मङ्गलं शुभलग्नं सावधान।